ओम ज्ञानाभिषेकांसि देवी भगवती सा बलादाकृष्य मोहाय महामाया प्रयच्छति दुर्गे स्मृता हरसि महेशदो सत्यै स्मृता मणिमणिमधुकान्तरासि दारिद्र्यदुःखभयहारिणि कात्वदन्या सर्वोपकारकरणाय सदा प्रचित्ता सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते शरणागति नाथ परित्राणपरायणे सर्वस्याधिपते देवी नारायणि नमोऽस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यत्राकिनो देवी दुर्गे देवी नमोऽस्तुते सर्वबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी वेदमेव त्वया कार्यम् अस्मद्वैरिविनाशनं योगानशेषान् वामासिदानां नैवन्नराणां वामासिदानाश्रया प्रयान्ति देवी सप्तशोकि सम्पूर्णम् अस्य श्रीदेवी कवचस्तोत्रमहामन्त्रस्य ब्रह्मार्षि अनुष्टुप् छन्दः महालक्ष्मी देवता प्रां बीजं प्रीशक्ति प्रोकेलवं श्रीमहालक्ष्मी प्रसादसिद्ध्यर्थे जटे विनियोगः ध्यानं सौवर्णाम्बुजमध्यगां प्रणयनां सौदामिनी सन्निभा शङ्खं चक्रवराभयं जदति विलोकनां विद्यते ग्रैवेयाङ्गरहारकुण्डलधराम् आकण्डलाभे सुरां ध्याये विद्यवासिनी शशिमुखां पार्श्वप्रपञ्चाननां चक्रं चक्रमधोदरिचरति विभ्रामितां तर्जनीं वामे शक्तिमसिंशरां कलयति त्रिचक्रशूलं भुजे सन्नद्धां विदितायुधैः परिवृतां मन्त्रे कुमारी जने ध्याये इष्टवरप्रदां हृदयनां सिंहाकिरूढां शिवां वाणीं पदेवरिमोहितदुस्तरयिनमग्धपाकिरष्टमञ्जायुरादिलानि तत्रङ्गमध्यनगरे अभिगम्यानां यक्षाङ्कयोगमासा त्रिपुरादिवासा शङ्कासितापशरभिन्नगरात्रिनेत्रा तिग्मेधरा सुरनया विलसत्किरीटा श्रीमहस्तिरां ससुरसिंहयुतां चतुर्धां दुर्वाणि वाङ्गुलीलवङ्गहरा नमामि मार्कण्डेयोवाच यद्गोप्यं परमं लोके सर्वरक्षाकरनृणां येन कस्य विधाख्यातं तन्मे ब्रूहिपितामहः ब्रह्मोवाच अस्ति गोप्यतमं विप्र सर्वभोगोपधारकं देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने प्रथमं शैलपुत्रीति द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रकण्ठेति कूष्माण्डेति चतुर्थं पञ्चमं स्कन्दमादेति षष्ठं कात्यायनीति च सप्तमं कालरात्रिः महागौरीति चात्मं नवमं सिद्धिदा प्रोक्तां नवदुर्गा प्रकीर्तिता भूतान्येतानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तु शत्रुमध्यगदोषणे विषमे दुर्गमे चैव भयाकाशरणं गता न तेषां ध्यायते किञ्चित् अशुभक्षणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं नहि यैस्तु भक्त्या सदा नूनं तेषां कृते प्रजायते ये त्वां स्मरन्ति देवेशि रक्षसे नाप्रसंशया प्रेतसत्तादुता मुण्डा वाक्यातीमपि शासनम् ऐन्द्रियगतसमारूढा वैष्णवीगरुडासना माहेश्वरी वृषारूढा महेश्वरीवाहना लक्ष्मी पद्मासना देवी पद्मावतारी प्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ग्रामी कंससमारूढा सर्वाभरणभूषिता विद्येतामालय सर्वा सर्वयोगसमन्विता नानाभरणशोभाढ्या नानारत्नैश्च शोभिता दृश्यते रथमारूढा देव्यक्रोधसमन्विता चङ्गं चक्रं गदां शक्तिं फलं च मसलायुधा वेददन्तो नरं चैव परशुभाषमेव च कुन्दायुधं त्रिशूलं च साङ्गायुधमनुत्तमं दैत्यानां वेदनाशाय भक्तानाम् अभयाय च
रक्षे दुरीच्यां लोभेरि ऐशान्यां शूलधारिणि ऊर्ध्वं ब्रह्माणि मे रक्षे अधस्ता वैष्णवी तथा एवं दशदिशो रक्षे चामुण्डा सर्ववाहना जया मे चाग्रतः पातु विजया पातु वृषभा अजिता वामहाश्वेतो चिरे चापराजितां शिखामुद्योगिनी रक्षे उमामूर्तिर्वस्थितां मालाभरीयराडेता भृगौ रक्षे यशस्विनी नेत्रयोतिप्रगण्डाता यमगण्डातनासिरे सङ्गिनी चक्षुषो मध्ये चोत्रयो विद्यवासिनी कपालो कालिका रक्षे कर्णमूले दुशाङ्करी नासिकायां सुगन्धाजा उत्तरोक्ते संसिका अधरे ताम्रतकला जिह्वायां तु सरस्वती दन्तानक्षत्रकौमारी कण्ठमध्ये तु चण्डिका गण्डिका चित्रगण्डाता महामाया तायुगे कामाक्षी त्रिभुवनरक्षे सर्वे सर्वमङ्गला ग्रीवाया भद्रकालीता पृष्ठवक्षे तनोदरे नीलग्रीवापति कण्ठे नलिकामलकोपरि खड्गदारुण्यमस्कन्धो बाहुमे वज्रधारिणी हस्तयोगङ्गिनी रक्षे अम्बिका चामुण्डीसुता महाशूलेश्वरी रक्षे पुरुषं रक्षे महेश्वरी तनौ रक्षे महादेवी मनश्शोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभिं च कामिनी रक्षे गुह्यं गुह्येश्वरी तथा बोधनाकारणे ब्रह्मे ब्रह्मविषवाहिनी कट्यां भगवती रक्षे जानुनी विद्यवासिनी यज्ञे महाकला ब्रह्मा जानुमध्ये विनायके गुल्फयो नारसिंहेशा पादपृष्ठे अमिदौजसी पादाङ्गुली श्रीधरीशा पादागस्तवासिनी नखादंष्टाकरालीशा केशां चैवोत्पकेशिनी व्योमगोपाणिगौभेरी गजवागीश्वरी तथा रक्तमञ्चापसामांसानि अस्ति मे साक्षि पार्वती आन्द्राणि कालरात्रितो पित्तं च मुकुलेश्वरी पद्मावती पद्मघोषे कपे चूडामणि सदा ज्वालामुखी नलज्वाला अभेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षे छाया चक्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्षे मे धर्मचारिणी प्राणापानो तथा व्यानं समानो दानमेव च वज्रहस्ताय मे रक्षे प्राणकल्याणशोभना रसे रूपे जगद्वेदा शब्दे स्पर्शे योगिनी सत्त्वं व्यस्तमस्तेव रक्षे नारायणी सदा आयुर्रक्षतु वाराहि धर्मं रक्षतु वैष्णवी यशकेतिं च लक्ष्मीं च धनं विद्यां च चक्रिणी गोत्रमिन्द्राणि मे रक्षे पशून्ये रक्ष चण्डिके पुत्रान् रक्षे महालक्ष्मी भार्यां रक्षतु भैरवी कन्दानं सुवरा रक्षे मातं क्षेमकरी तथा राजद्वारे महालक्ष्मी विजया सर्वदस्थिता रक्षाहीनं दुयस्थानं वर्धितं भवतेन तु तत्सर्वं रक्षणे देवी जयन्ती पापनाशिनी परमेकं न रक्षेतु यदि शुभमात्मनां भवतेनां कृतो नित्यं यत्र यत्र विगच्छति तत्र तत्र तलाभस्थ विजयसावकामिका यज्ञं चिन्तयते कामं तं प्रमाणोति निश्चितं परमैश्वर्यमूलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्या सङ्ग्रामेश्वरयाचितां त्रैलोक्यविभवेशूया कवचेनामृतः पुमान् इदं देव्यावृतं देवानामपि दुर्लभं यत्पठे प्रयतो नित्यं प्रसन्त्यं श्रद्धयान्विता दैवी कला भवेत् तस्य त्रैलोक्ये चापराजिता जीवे वक्षसरं सागरम् अपमृत्युविवर्जिता नश्यन्ति व्याधयः सर्वे लोका विस्फोटदातया सागरं जङ्गमं चापि कृत्रिमं चापि यद्विषम् आभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूतयागे जयास्त्रेव जयदासोपदेशिकां सहया कुलजा माला दाविनी शाकिनी तथा
Kurban bisa terakhir sanji
तेन क्षयं कोशो भविष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिवा तत्र विप्रासमाभ्यासे वैश्यमेनं ददर्शसा सपृष्टस्तेन हस्तम्भो हेतुश्चाकरणेन्द्रका सशोभैव अस्माकं दुर्मना इव युज्यसे विद्याधन्यवदस्तस्य उपगे प्रणयोगितं प्रत्युवाचसता वैश्य प्रस्वयावनगोत्रपं वैश्यवाच समाधिर्नाम वैश्योऽहम् उत्पन्नो गणयाकुले पुत्रदारे निरस्तच्चं धनलोपादसाहुरे विहीनस्वजनेतारे पुत्रैरादाय मेधनं वनमभ्यागतो दुःखी निरस्तच्चाप्तबन्धुभिः सोपज्ञवेत्ते पुत्राणां कुशलाकुशलात्मिका प्रवृत्ति स्वजनानां कारणा किन्न तेषां गृहे क्षेमं अक्षेमं किन्न साम्प्रतं कथं ते किन्न सद्वृत्ता दुर्वृत्ता किन्न मे सुता राजोवाच येनिरस्तो भवान् दुर्गै पुत्रदायाभिर्धनै तेषु किं भवतः स्नेहम् अनुबध्नाति मानसं वैश्यवाच एवमेतद्यथा प्राह भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्कृतकामना यस्यद्यपि प्रस्नेहं धनलुब्धैर्निराकृता पतिस्वजनमार्थं च आर्तिदेष्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेमप्रवणं चित्तं विगुणेषु विबन्धुषु तेषां कृते मे विश्वासो मनस्यञ्च जायते करोमि किं यन्न मनः तेषु प्रीतिषु निष्ठुरं मार्कण्डेयोवाच करस्तौ सतितो विप्र तं मुनिं समुपस्थितो समाधिर्नाम वैश्योऽसौ स च पापिव सत्तमां कृत्वा कृतौ यथा न्यायं यदा कन्देन संविदम् उपविष्टो कदाकाशे चक्रदुर्वैश्यपातिरो राजुवाच भगवान् त्वामहं प्रष्टुम् इच्छाम्येकं वदस्व दुःखाय यन्मे मनसा स्वचित्ताय तथा विना मम त्वं गतराज्यस्य राज्याङ्गे सर्वेष्वपि जानतोऽपि यदाज्ञस्य किमेतन्मुनिसत्तमा अयं च निवृत्तपुत्रे काले प्रत्यस्तदोषिता स्वजनेन च सन्ध्यका तेषु पाति कदाप्यदि एवमेतत्तवाहं च गावप्यत्यन्तदुःखितो दृष्टदोषेऽपि विषये महत्वा कृष्णमानसो तत्किमेतन्महाभागा यन्मोहो ज्ञानिनोरपि महासिनभवत्येष विवेकान्तस्य मुहता ऋषिर्वाच ज्ञानमस्ति समस्तस्य यद्गौ विषयगोचरे विषयाश्च महाभागा यापि दैवं प्रजप्रथत् दिवादा प्राणिनः केचि व्याप्रावन्ताः सदा परे तेजि दिवातारतो प्राणिनः तुल्यदृशया ज्ञानिनो मनुजा सत्यं किं नु वेद कि केवलं यतो विज्ञानिनः सर्वे पशुपक्षिमृगादया ज्ञानञ्जनमनुष्याणां यद्देषां मृगपक्षिणां मनुष्याणां यद्देषां तुल्यमन्यततोभयो ज्ञाने विसति पश्येतां पदाङ्गाच्छापतञ्जुषो गणमोक्षाकृतान् मोहा पीड्यमानान् विच्युता मानुषा मनुजव्याघ्रा सात्वियाः सुधां प्रति लोकात् प्रत्युपकाराय नन्वेतां किं न पश्यसि तदापि ममरागर्ते मोहगर्ते निपातिता महामाया प्रभावेन संसारस्थितिकारिणा तन्नात्र विस्मयकार्यो योगनिद्राजगत्पदे महामाया कलेशेषा तया सम्मोह्यते जगत् ज्ञानिनामभिषेदांसि देवी भगवती सा बलाथा कृष्णमोहाय महामाया प्रयच्छति तया विसर्जते विश्वं त्रैलोक्यं सचराचरं सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्ते हेतुभूता सनातनी संसारबन्धहेतुष्टा सैव सर्वेश्वरेश्वरी राजोवाच भगवद्वादिसा देवी महामायेति भगवान् देवी
पश्यामि ततो ब्रह्मविदाम्बरा ऋषिर्वाच नित्यैव सा जगन्मूर्ति तया सर्वमिदं कृतं तदा वेदसमुत्पत्ति बहुधा श्रूयतामः देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्नेति तदा लोके सा मिथ्याप्यभिधीयते योगनिद्रां यदा विष्णु जगत्येकात्मविकृते आस्ते यथेषमवच कैपाले भगवान् प्रभो तदा द्वावसुरौ घोरौ विद्याधौ मधुकैटभौ विष्णुकर्णायो भूतौ अग्रब्रह्माणमुद्यतौ सनाभिगमने विष्णु शिरो ब्रह्मा प्रजापति दृष्ट्वा तामसुरौ चोग्रौ प्रसुप्तं जनार्दनं तुष्टावयोगनिद्रान्तं एकाग्रहृदयस्थिता विबोधनाकाय हरे हरिनेत्रकरालया विश्वेश्वरी जगद्धात्रे श्रीसंहारकारिणे निन्द्रां भगवती विष्णु अरुणां तेजसा प्रभो ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका अर्थमात्रात्मिका नित्या या युच्चाया विशेषता त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयैव धार्यते विश्वं त्वयैव सृज्यते जगत् त्वयैव पाल्यते देवी त्वमस्यन्ते च सर्वदा विसृजौ सृष्टिरूपाकं तिरिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये महावीर्या महामाया महामेधा महास्मृति महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं हि सर्वस्य गुणत्रय विभागिनी कालरात्रिर्महारात्रि मोहरात्रि सदारुणा त्वं श्री त्वं ईश्वरी त्वं ह्री त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टि तथा तुष्टि त्वं शान्ति शान्तिरेव च गर्भिणी शूलिनी घोरा गदिनी चक्रिणी तथा संहिनी कापिनी बाणभूषुण्डी परिहायुधा सौम्या सौम्यतरा शेषा सौम्यव्यक्ति सुन्दरी परा पराणां परमा त्वमेव परमेश्वरी यच्च निन्दिक्वतिर्वस्तु सरसत्वादिलात्मिके तस्य सर्वस्य या शक्ति सा त्वं विष्णूयसे तथा यया त्वया जगत्सृष्टा जगत्पादादियो जगत् स्वापि निद्रापसन्नीता तस्त्वं स्तोतुमिहेश्वरा विष्णु शरीरधरणम् अहमीशानमेव च कालिदासे यतोस्तत्त्वां तस्तोत्रं शक्तिमान् भवेत् सावनितं प्रभावैश्वरी उदारे देवी संस्तुता मोहयैतौ दुरादर्शौ असुरौ मधुकैटभौ प्रभोदन्तरस्वामी नीलहासुरोभिः बोधचक्रियकामस्य अङ्गुमेतौ महासुरौ ऋषिर्वाच एवं सुधाकरा देवी तामसी तत्त्ववेदसा विष्णु प्रबोधनाय निबन्धो मधुकैटभौ नेत्रास्य नासिका बाहु हृदयेभ्यस्तभोजसा निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मना उत्पस्थौ जगन्नाथा तया मुक्तो जनार्दना एकात्मवेदि शयना ततः सदृशेजतौ मधुकैटभौ दुरात्मानो अतिवीरपराक्रमो क्रोधरक्तेक्षणो बन्धौ ब्रह्माणं जनिरोद्यमौ समुत्थाय ततस्ताभ्य युयुधे भगवान् हरि पञ्चवर्षसहस्राणि बाहुप्रहरणो विभो तावप्यधिगतोन्मत्तौ महामायाविमोहितौ उक्तबन्धौ वरोस्मत्तौ प्रियतामिति केशव श्रीभगवानुवाच भवेदामद्यमे तुष्टौ महवद्याहुभावपि किमन्येन वरेणात्र एतावद्विकृतं मया ऋषिरुवाच वन्दिताभ्यामिति तदा सर्वमापोपयं जगत् विलोक्यताभ्यां गतियो भगवान् कमलेक्षणाम् आवां विनयक्रोधी सलिलेन परिप्लुता ऋषिरुवाच तदेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण
चिन्ने जगने शिरसीतयो एवमेषा समुत्पन्ना ब्रह्मणा संस्कृता स्वयं प्रभावस्यादेयातु भूयशृण्वदामि ते अयि ॐ इति श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये मधुरैरववर्णनं नाम प्रथमोऽध्यायः। इति प्रथमचरितं समाप्तं। सर्वदेवीनां संकीर्तनं श्रीमहादेवी नमः। चक्राधिपदेवी स्तुति नारायणाध्यायम्। ओम नमः चण्डिकायै अथ चतुर्थोऽध्यायः। चक्राधिपदेवी स्तुति ध्यानम्। ओम कालाभ्यापां कटाक्षै अधिगुणभयदा मौलिबद्धे दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमभिलये उद्गमन्ते त्रिनेत्रां सिंहस्तम्भादिरूढां त्रिभुवनाभिरं तेजसा पूरयन्ते ध्याये दुर्गां जयाख्यां पुरुषपरिवरां सेवितां सिद्धिकामे। ॐ ऋषिर्वाच चक्रादयसुरगणां निकटेति वीर्ये तस्मिन् दुरात्मै सुरारिबले च देव्यां तां पुष्पो प्रणतिनम्रशिरोधरां सा वाग्विप्रकर्षपुलगोद्गमचारुलेखा देव्यायया कथमिदं जगदात्मशक्त्या निःशेषते भगवशक्तिसमूहमोद्यां ताम् अम्बिकाम् अखिलदेवमहर्षिपूज्यां भक्त्या नदात्मविददातु शुभानि साना यस्या प्रभावमधुजं भगवानन्दो ब्रह्मा हरतैवमोहनं वरक्षां सा चण्डिका जगत्परिपालनाय नाशाय शुभवयस्य मतिं करोतु या श्री स्वयं सुहृदिनां भवनेश्वरश्री पापात्मनां हृदयां हृदयेषु बुद्धिः श्रद्धा सदा कुलजना प्रभवस्य लज्जा तां त्वां नता स्म परिपालय देवि विश्वं किं वर्णयाम तव रूपमचिन्त्यमेतत् किं चालीयमस्मृत्यकारि पुरी किं चापवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसु देवगणादिषु तेजस्सहस्रजगतां त्रिगुणाभिलोषै न ज्ञायते हरिहरापि विरप्यपादां सर्वाश्रयाभिललितं जगतं शभूतम् अव्याकृतादिपरमा प्रकृतिस्तमान्यां यस्या समस्तसुरदा समुदीरणेन प्रत्यं प्रयाति सर्वेषु देवी स्वाकाशिवैकृतगणस्य शक्तिहेतु उच्चारसे वदलेव भजति स्वपराः या मुक्तिहेतुरविचिन्त्य महाव्रतात्वम् अभ्यस्यसे सुनियतिप्रियकर्तृसारे मोक्षादिरे मुनिरसतसमस्तदोषै विद्यासिका भगवती वदनमान्यदेवी चक्रात्मिका सुविमलसनिचामिलान बुद्धिररण्यपरपाटपकांसमान्या देवी त्रयी भगवती भवपावनाय वार्ताच सर्वजगतां परमाद्यमन्त्री मेधासि देवी विजयाखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनौचसङ्गा श्रीकैलासहृदयैकथादिवासा गौरीकमेव श्रीमौलिकृता विलासासमारं परिपूर्णचन्द्र विद्वान्कारिगणगौतमकान्तिकान्तम् अत्यद्भुतं प्रकृतमाकर्षाकथापि वक्त्रं विलोक्य सहसा हंसासुरेण दृष्ट्वा विदेवि कुपिलं भृगुणीकराणम् उद्यक्षशाङ्खसदृशश्च वियज्ञसद्या प्राणानुमोदमविषत्पददीपचेत्रं कैतीव्रदेवि कुपिलाम्बरदर्शनेन देवी प्रसीद परमा भवती भवाय सद्यो विनाशय शिवो भवती कुलानि विज्ञातमेकतुलैवलस्तमेध नीलं प्रणक्ष्य विपुलं महिषासुरस्य तेषां नदा जनपदेषु धनानि तेषां यथा जिनकतीलनिधर्मभक्ता गण्यातयेव निकृतात्मरप्रत्यगारा येषां सदा विनयता भवती प्रसन्ना धन्यानि देवि सकलानि सदैव कर्माणि अत्यावृतप्रतिदिनं सुकृतीकरोति स्वर्गप्रयाति ततो भवति प्रसादात् लोकत्रये विफलदानविदेवितेन दुर्गे स्मृता परसिद्धिमशेषजन्तो स्वस्ति
मदिमतीव शुभांगराशि दारिद्र्यदुःखभयहारिणी काकुलन्या सर्वोपकारकरणाय सदा प्रचित्ता एवेन्द्रवे देवमयि सुमङ्गलैरे कुर्वन्तु नाम नरकाय चिराय पापं सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु मत्वेदिनो नमितान्निहं सिदेवि दृष्ट्वैव किन्न भवति प्रकरोति भस्म सर्वासुरानरिसुयत्प्रतिनोति शस्त्रं लोकान् प्रयान्तु विभवोऽपि शस्त्रपूर्णा इदं मदिर्भवति देशविदेशु साध्वी खड्गप्रभा निजनविस्फुरणैकरोग्रे शूलाग्रकान्तिदिवहेन सुराणां यज्ञागता विजयमंशुमविन्दुखण्ड योग्याननं कविलोकहितां कवेदं दुर्गतवत्तसमनं कवदेवि श्रीलं रूपं तदेतदिजं तुल्यमन्ये वीर्यं च मन्त्रकृतदेव पराक्रमाणां परिवेशविप्रकटितैव तयात्वयेकं येनोपमा भवतु तेज पराक्रमस्य रूपं च शत्रुभयहारिपुत्रा सिद्धेव समरनिष्ठुरराजर्षा त्वय्येव देवि वरदे पुनः परिलोकनेन दलितं त्रिगुणासनेन प्रातं त्वया समरमुद्धरितेऽपि मत्वा नीलादिवं त्रिगुणाभयमप्यपातम् अस्माकं मङ्गलसुराय भवं नमस्ते शूलेन पाकिनो देवी पाकिगर्भेण चाम्बिके गड्डास्वरेण न पाकि तापत्यानीश्वरेण च प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यापदेश्वरीं सौम्यानि यानि रूपाणि त्रैलोक्ये विदधन्ति यानि चाप्यन्तभोजानि तैरक्षासां तथा भुवं गड्गशूलगदादीनि यानि चाप्राणि जैविके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वदा ऋषिरुवाच एवं सुरासुरे दिव्ये कुसुमैकन्दनो भवे अक्षिराजगदां धात्रे तथा गन्धानुलेपने भक्त्या समस्तैर्दृशे दिव्यलोकैषु भोगितां प्राकप्रसादसुमुखी समस्तान् प्रणतान् सुरा देव्युवाच प्रियतां मृगशा सर्वे यदस्मत्तोऽपि वाञ्छितं देवपूर्वो भगवत्यामृतं सर्वं न किञ्चिदवशिष्यते यदयं निकटः शत्रु अस्माकं महिषासुरा यदि वापि वयोधेन त्वयास्माकं महेश्वरी संस्मृता पुण्यो हिंसेता परमापदा यच्च मध्यस्थवै देवी त्वं दोष्यत्यमलानने तस्य विद्यद्विभवै धनदारादिसम्पदां वृद्धयेस्मत् प्रसन्ना त्वं भवेदा सर्वदाम्बिके ऋषिर्वाच इति प्रसादिता देवै जगदोपेतधात्मना तदेत्युक्त्वा भद्रकाली बभूवान्नर्पितानृपा इत्येतत्परिता भूवा सम्पूर्णा यथा पुरा देवी देवशती देव्यो जगत्प्रयतिकल्पिनी पुनश्च गौरी देवासा समुद्भूता यथा भगवत् वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयो रक्षणाय च रोगाणां देवानामुपकारिणी तच्छृणुश्रमयाख्यातं यथा वकथयामि ते श्रीमार्कण्डेयपुराणे सार्वज्ञे मन्वन्तरे देवी माहात्म्ये शङ्काविग्रहदेवी स्तुतिर्नाम चतुर्थोऽध्यायः इति मध्यमदिनं समाप्तं सर्वत्रदेवी नाम संकीर्तनं श्रीमहादेवी नमः सुन्दरि माधवी चन्द्रसहोदरि हे माये मुनिगणमण्डितमोक्षप्रदायिनि मञ्जुलवासिनि वेदनुते पङ्कजवासिनि देवसुपूजितसद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदनकामिनि आदिलक्ष्मी सरपालय माम्
ప్రమాదిని కామిని వైదికయోగిని వేదమయే తీరకమల్భవ మంగళయోగి మంగళనివాసిని మంగళనుతే మంగళదాయిని అంబుజవాసిని దేవగణాధిపపాదయుతే జయ జయ హే మధుసూదన కామిని ధాన్యలక్ష్మి కరపాలయ మాం జయ వరవాసిని వైష్ణవి గాత్రి మంత్రస్వయోగిని మంత్రమయే సురగణ పూజిత శీల ఫలప్రద స్నాన విలాసిని శాంతనుతే భవభయహారిణి పాప విమోచిని సాధు జనార్దిత పాదయుతే జయ జయ హే మధుసూదన కామిని ధైర్యలక్ష్మి కరపాలయ మాం జయ జయ దుర్గవినాశిని కామిని సర్వఫలప్రద శాస్త్రమయే జయ జయ సురకపాదికమావృత పరిజన మండితయోగనుతే హరిహర బ్రహ్మనుభూతిత సేవిత తాపనివారణ పాదయుతే జయ జయ హే మధుసూదన కామిని జయలక్ష్మి యోగిన పాలయ మాం హరిహర వాకన మోహిని చక్రిణి శాంతవివర్ధిని జ్ఞానమయే గుణగణపాలిని లోకవిదైని సర్వసురపూజిత కాననుతే సకల సురాసుర సేవమునీశ్వర మానవవందిత పాదయుతే జయ జయ హే మధుసూదన కామిని సందానలని కరపాలయ మాం జయ కమలాసిని సర్వదిదాయిని జ్ఞాన వికాసిని గానమయే అనుదిన అర్చిత కుంకుమ దోధర పూజిత వాసిత పాద్యనుతే కనకరాకృతి వైభవ వందిత శంకర దేశిక మాన్యపదే జయ జయ హే మధుసూదన కామిని జయలక్ష్మి కరపాలయ మాం ప్రణతతుదే జరి వాజరి వాగరి శోక వినాశిని రత్నమయే మణిమయ పూజిత కన్న విభూషణ శాంతిక మాగత హాస్యముఖే నవనిధిదాయిని పరిమళకారిణి కామిల ఫలప్రద భక్తయుతే జయ జయ హే మధుసూదన కామిని విద్యాలక్ష్మి కరపాలయ మాం దివి దివి సింధిమి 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 సుందరినాథ పూర్ణమయే కుమ కుమ కుంకుమ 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 సంగతినాథ వాద్యనుతే వేద పురాణే వికాసతు పూజిత వైదిక మాత ప్రదర్శయుతే జయ జయ హే మధుసూదన కామిని ధనలక్ష్మి రూపేణ పాలయ మాం ధనలక్ష్మి రూపేణ పాలయ మాం ధనలక్ష్మి రూపేణ